कारकस्य सामान्य परिचयः कारके इत्याकारकं यत् सूत्रम् अधिकारसूत्रं तस्य व्याख्यानं यथाशास्त्रम् अस्माभिः सम्पादितम्। अत्र कारकं कारकेति सूत्रम् अधिकृत्य याः याः संज्ञाः विद्यन्ते तासु संज्ञासु शेखरे आदिमा संज्ञा कर्म संज्ञा विद्यते। कर्म संज्ञा विधायकं सूत्रं श्रीमद्भिः सर्वैः सम्यक्तया अवगम्यते। कर्तुरीप्सित तमं कर्म इति सूत्रं सर्वैः भवद्भिः अवबुध्यते यत् कर्म संज्ञा विधायकम् इदं सूत्रं। बाल्यतः एव इदं सूत्रं भवद्भिः सर्वैः विद्वद्भिः अधीतम् अभ्यसितञ्च बाल्यकालादेव। एतस्य सूत्रस्य वृत्तिः अपि सर्वैः अभ्यसिता। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञकं स्यात् अत्यन्तं प्रसिद्धा एतस्य सूत्रस्य वृत्तिः। मन्येऽहं सर्वे एनां वृत्तिम् अवगच्छन्ति, किन्तु या वृत्तिः सर्वेषु वृत्तिग्रन्थेषु लिखिता विद्यते सा वृत्तिः समीचीना न वा? समीचीना चेत् कथम् आगता? सूत्रे यद्यत् पदं विद्यते तत्तत् उपस्थापितार्थद्वारा इयं वृत्तिः कथं निर्गता इति प्रश्नः सर्वेषां मनसि भवति स्म च। तत्र एतत् सूत्र व्याख्यानक्रमे अहं क्रमशः भवतां पुरतः पदकृत्यं पदार्थोपस्थापन पुरस्सरं सूत्रस्य वाक्यार्थबोधम् अहम् उपस्थापयामि क्रमेण। तत्र कर्तुरीप्सित तमं कर्म इत्याकारकं यत् कर्म संज्ञा विधायकं सूत्रम् अत्र सूत्रे त्रीणि पदानि सन्ति। केवलं लघुशब्देन्दुशेखरे एतस्य सूत्रस्य यद् व्याख्यानं विद्यते तद् व्याख्यानात् पूर्वम् एतस्य सूत्रस्य भूमिका प्रस्तावना अवश्यम् अवगन्तव्या, येन शेखरग्रन्थे प्रवेशः स्यात्। तदर्थं सूत्रस्यास्य भूमिका भागम् अहम् आदौ उपस्थापयामि। सावधानेन सर्वेपि शृण्वन्तु। तत्र कर्तुरीप्सित तमं कर्म इत्यस्मिन् सूत्रे त्रीणि पदानि विद्यन्ते। कर्तुः इति षष्ठ्यन्तं पदं वर्तते। ईप्सित तमम् इत्याकारकं प्रथमान्तं पदं विद्यते। कर्म इत्यपि प्रथमान्तं पदं विद्यते। इति रीत्या अत्र सूत्रे त्रीणि पदानि सन्ति। कारके इत्यस्य अधिकारः आगच्छति, प्रथमार्थे च सप्तमी, एवञ्च कारकं कर्मसंज्ञकम् इति रीत्या अर्थः आगच्छति। किन्तु इदानीं कर्तुः ईप्सित तमम् अनयोः पदयोः अर्थः कः? तत्र अनयोः पदयोः यः अर्थः प्रसिद्धः तदर्थ निरूपणात् पूर्वम् ईप्सित तमम् इति पदस्य विवरणं व्याख्यानम् अस्माभिः इदानीं क्रियते। यतोहि यावत्पर्यन्तम् ईप्सित तमम् इत्याकारकस्य पदस्य व्याख्यानं न स्यात् तावत् कर्तुः इत्यत्र कथं षष्ठ्यर्थः कः इत्यपि विचारः कर्तव्यो नैव भविष्यति। अतः कर्तुः इत्याकारकस्य पदस्य विवरणात् पूर्वम् ईप्सित तमम् इत्याकारकस्य पदस्य व्याख्यानम् अत्यन्तम् अपेक्षितं प्रकृतिप्रत्यये पुरस्सरम्। तत्र ईप्सित तमम् इत्यत्र प्रथमान्तं पदं यद् वर्तते तस्मिन् पदे आप धातुः, तदनन्तरं सन प्रत्ययः, तदनन्तरम् अक्ता प्रत्ययः, तदनन्तरं तम प्रत्ययः। भवन्तः अवगच्छन्तु। पुनः अहं कथयामि। आप धातुः आप व्याप्तौ व्याप्तिः सम्बन्धः सम्बन्धार्थकः आप धातुः। तदनन्तरम् आप धातोः सन प्रत्ययः धातोः कर्मणः समान कर्तृकादि इच्छायां वा इति सूत्रेण इच्छायां सन प्रत्ययः आगच्छति आप धातोः। यदि आप धातोः सन प्रत्ययः आगच्छति तदा सन्निभोः इति सूत्रेण आदौ आप धातुः द्वित्वं भवति आप सा इति। अत्र लोपो अभ्यासस्य इति सूत्रेण अभ्यासस्य आप इत्यस्य लोपो भवति। एवञ्च एकः अवशिष्टभागः आप सन इति। तत्र आप ज्ञप्रविधाम ईत इति सूत्रेण आप धातु घटकस्य आ इत्यस्य स्थाने ईकारो भवति।
एवंच ईप्स इत्याकारकः शनन्तः धातुः इदानीं सिद्ध्यति। मन्येऽहं भवद्भिः सर्वैः ज्ञातम् ईप्स धातुः इदानीं निष्पन्नः। शनन्तात् ईप्स धातोः पुनः मतिबुद्धिपूजार्थेभ्यः इति सूत्रेण कर्मणि अक्ता प्रत्ययः आगतः वर्तमाने। वर्तमाने काले कर्मणि च अक्ता प्रत्ययः शनन्तात् ईप्स धातोः आगतः। यदि अक्ता प्रत्ययः शनन्तात् धातोरागतः तदा ईप्सिता इति सिद्धिः जाता। ईप्सिता इत्यवस्थायां ता प्रत्ययस्य बलाद्यार्धातुकस्य सत्वात् ईडागमः ईडागमः जातः। एवंच ईडागमे कृते सति ईप्सित इत्याकारकं पदम् अक्ता प्रत्यांतं भवति। तदनन्तरम् अतिशयने तंबिष्ठनौ इति सूत्रेण अतिशये अर्थे तम प्रत्ययः भवति। अतिशयेन ईप्सितम् ईप्सिततमम्। एवं रीत्या प्रकृति प्रत्यय विभागस्य एवंच प्रकृति प्रत्यय विभाग द्वारा पदस्य अन्वाख्यानम् इदानीं भवतां समक्षे मया सम्पादितम्। किन्तु तत्तत् प्रत्ययस्य या प्रकृतिः तस्याः कः अर्थः, अनयोः प्रकृति प्रत्ययोः अर्थयोः का संसर्गः, कथं प्रकृत्यर्थस्य प्रत्यार्थे अन्वयः, एवंच एतत् सर्वमपि विचारयितुम् अहम् इदानीं प्रयते। तत्र मया पूर्वं कथितम् आप धातोः अर्थः सम्बन्धः। सम्बन्धार्थको अयं धातुः आप लिव्याप्तौ तर्हि व्याप्तिर्नाम सम्बन्धः। अतः आप धातोरर्थः सम्बन्धः। यदि सम्बन्धः अर्थः सन प्रत्यार्थः इच्छा, यतोहि इच्छायां सन प्रत्ययः आगतः अतः सन प्रत्ययस्य अर्थः इच्छा। एवंच अक्ता प्रत्ययः कर्मणि आगतः अतः अक्ता प्रत्ययस्य अर्थः विषयताश्रयः। तर्हि विषयताश्रयः अक्ता प्रत्ययस्य अर्थः, इच्छा सन प्रत्ययस्य अर्थः, सम्बन्धः धातोरर्थः, एवंच तम प्रत्ययस्य अर्थः अतिशयः। इति रीत्या एते पदार्थाः आगच्छन्ति प्रकृत्या प्रत्ययेन च। तर्हि एतेषां पदार्थानां कथम् अन्वयः? तर्हि सम्बन्धः यः धात्वर्थः स च सम्बन्धः कः? सम्बन्ध विशेषस्य जिज्ञासा इदानीं तावदुत्पन्ना भवति। यथा राज्ञः पुरुषः राज्ञः इत्युक्ते कः संसर्गः, षष्ठ्यर्थः सम्बन्धः, किन्तु सम्बन्ध विशेषः कः इत्याकारिका जिज्ञासा। यथा षष्ठीयस्थले भवति तथैव अत्रापि आप धात्वर्थः सम्बन्धः, सम्बन्धस्तु सामान्यः, तर्हि विशेषः सम्बन्धः कः इति जिज्ञासा अवश्यं तावत् भवति। अतः कः सम्बन्ध विशेषः इति जिज्ञासायां सत्यां तावदुच्यते अस्माभिः। अत्र सम्बन्ध विशेषः कः अस्ति इति जिज्ञासायां कर्तृपदार्थ विशेषणीभूतः। कर्तृपदार्थः कः? प्रकृतधातुपात्र प्रधानीभूत व्यापाराश्रयः। तर्हि प्रकृतधातुपात्र प्रधानीभूत व्यापाराश्रय रूपः यः कर्तृपदार्थः, तस्मिन् पदार्थे कुक्षिप् प्रविष्टः यः व्यापारः तद्द्वारकः कश्चन सम्बन्ध विशेषः अत्र गृहीतव्यः। भवद्भिः मन्येऽहम् अवगतं कर्तृपदार्थ विशेषणीभूतः यः व्यापारः तद्द्वारकः धात्वर्थ सम्बन्ध विशेषः ग्राह्यः। तर्हि कर्तृपदार्थ विशेषणीभूतः इत्युक्ते प्रकृतधातुपात्र प्रधानीभूत व्यापाराश्रय रूपः कर्तृपदार्थः। तत्र व्यापारः कुक्षिप् प्रविष्ट व्यापार द्वारकः एव संसर्गः धात्वर्थ संसर्गेण ग्राह्यः। धातु वाच्य संसर्गेण संसर्गः ग्राह्यः। एवंच व्यापार द्वारकः संसर्गः कः? फल विशिष्ट व्यापार विशिष्ट फलाश्रयत्व रूपः। तर्हि व्यापार द्वारकः संसर्गः व्यापार विशिष्ट फलाश्रयत्व रूपः संसर्गः। तर्हि कश्चित् प्रक्षति चेत् आप धात्वर्थः सम्बन्धः सम्बन्ध विशेषः कः? तदा अवश्यम् इदं वक्तव्यं व्यापार विशिष्ट फलाश्रयत्व रूपः संसर्गः। तर्हि व्यापार विशिष्ट फलाश्रयत्व रूपः संसर्गः। तर्हि व्यापारः कथं तत्र संसर्गे आगतः? तदा उपस्थितत्वात्। उपस्थितं परित्यज्य अनुपस्थित कल्पने प्रमाणाभावः। अतः प्रत्यासत्तिन्यायेन कर्तृपदार्थः उपस्थितः तत्रापि विशेषणीभूतः व्यापारः उपस्थितः। अतः कर्तृपदार्थ विशेषणीभूत व्यापार द्वारका व्यापार विशिष्ट फलाश्रयत्व रूपः आपधात्वर्थः सम्बन्धः संसर्गः ग्राह्यः। एवंच सिद्धः इदानीम् आपधात्वर्थ सम्बन्ध विशेषः व्यापार विशिष्ट फलाश्रयत्व रूपः। तर्हि व्यापार विशिष्ट फलाश्रयत्व रूपः आपधात्वर्थः प्रकृत्यर्थः। एतादृशस्य प्रकृत्यर्थस्य
व्यापार विशिष्ट फलाश्रयत्व रूप प्रकृत्यर्थस्य स्वप्रकारकत्व संसर्गेण इच्छायामन्वयः यह धात्वर्थः संबंध विशेषः व्यापार विशिष्ट फलाश्रयत्व रूपः तस्य संसर्गस्य धात्वर्थस्य धातुवाच्यस्य संबंध विशेषस्य व्यापार विशिष्ट फलाश्रयत्व रूपस्य स्वप्रकारकत्व संबंधेन सनर्थेच्छायाम अन्वयः सन प्रत्यार्थः या इच्छा तस्याम इच्छायां धातुवाच्यस्य व्यापार विशिष्ट फलाश्रयत्व रूपस्य संसर्गस्य संबंधस्य अन्वयः यदि स्वप्रकारकत्व संसर्गेण अन्वयः तस्मात् ईप्स इत्यस्य अर्थः आगतः प्रकृति प्रत्यार्थ विशिष्टः अर्थः आगतः ईप्स इत्यस्य व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा इति ईप्स इत्यस्य सनंत धातोर अर्थः आगतः यह सनंत धातुः ईप्स धातुः तस्य अर्थः व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा तर्हि व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा ईप्स धात्वर्थः तदनन्तरं गत मतिबुद्धि पूजार्थेभ्यः इति सूत्रेण कर्मणि वर्तमाने च अक्ता प्रत्ययः आगतः तर्हि अक्ता प्रत्ययस्य अर्थः विषयताश्रयः विषयता विशिष्टः विषयताश्रयः यदि विषयताश्रयः अक्ता प्रत्ययस्य अर्थः तर्हि अक्ता प्रत्यार्थ विषयताश्रयस्य एकदेशे विषयतायां निरूपितत्व संबंधेन सनर्थ इच्छायाः अन्वयः यह सन प्रत्यार्थः इच्छा तस्याः इच्छायाः निरूपितत्व संबंधेन अक्ता प्रत्यार्थ पदार्थै अक्ता प्रत्यार्थैक देश विषयतायां अक्ता प्रत्यार्थैक देश विषयतायां सनर्थ इच्छायाः निरूपितत्व संबंधेन अन्वयः एवंच विषयतायाः स्वरूप संबंधेन आश्रय अन्वयः आश्रयस्य भेदेन कारके अन्वयः कारकस्य भेदेन कर्मणि अन्वयः एवंच सूत्रार्थः संपन्न ईप्सित पदस्य अर्थः संपन्नो भवति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तादृश विषयताश्रयः विषयताश्रयीभूतं यत् कारकं तत् कर्म संज्ञकं स्यात् एतावान् ईप्सितं कर्म इत्यस्य अर्थः इदानीं निष्पन्नः पुनः अहं भवतां पुरतः कथयामि शृण्वन्तु सावधानेन यतोहि यदि एतावान् अर्थः एतावती वृत्तिस्माभिः न निष्पाद्यते तदा ग्रन्थे प्रवेशो न भविष्यति ग्रन्थस्य विस्फोरणं सम्यक्तया न भविष्यति अतएव आदौ सूत्रार्थम् अहम् उपस्थापयामि अत्र वाक्यार्थ विचार प्रसंगे पुनः अहं कथयामि यत् धात्वर्थः व्यापार विशिष्ट फलाश्रयत्व रूपः धात्वर्थस्य व्यापार विशिष्ट फलाश्रयत्व रूपस्य अर्थस्य स्वप्रकारकत्व संबंधेन सनर्थ इच्छायाम अन्वयः सनर्थ इच्छायाः निरूपितत्व संबंधेन अक्ता पद प्रत्यार्थैक देशे विषयतायाम अन्वयः विषयतायाः स्वरूप संबंधेन आश्रय अन्वयः आश्रयस्य भेदेन कारके अन्वयः कारकस्य च कर्म पदार्थ कर्म इत्यत्र अन्वयः एवंच ईप्सितमं कर्म इत्यस्य अर्थो भवति प्रकृत अर्थः भवति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तद विशिष्टः यः आश्रयः तादृशस्य आश्रयभूतस्य कारकस्य कर्म संज्ञा एतावान् अर्थः ईप्सितमं कर्म इत्यस्य निष्पद्यते तत् इदानीं यदि ईप्सित पदम् आप धातु निष्पन्नम् इति निश्चितम् यतोहि ईप्सित शब्दस्य अर्थद्वयं प्रसिद्धं शास्त्रे वर्तते एकः अर्थस्माभिः निष्पादितः आप धातुः सन प्रत्ययः एवं रीत्या ईप्सित तमम् इत्यस्य अर्थः निष्पादितः किन्तु इदानीं प्रकृत फल व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तद विशिष्टः यः आश्रयः तदभिन्नं यत् कारकं तत्कारकं कर्मसंज्ञकम् एतादृश विचार प्रसंगे मया इदानीं न विचारितः अतिशयः यः अर्थः तम प्रत्ययस्य तस्य अन्वयः कुत्र भवति अत्र विचारः इदानीं न कृतः क्रियते श्रूयताम् अवशिष्टः जातः तर्हि तम प्रत्ययस्य अर्थः अतिशयः आसीत् अतिशयेन ईप्सितम् ईप्सितमम् तर्हि तम प्रत्यार्थस्य अतिशयस्य कुत्र अन्वयः इच्छायाम् अन्वयः संबंधे वा अन्वयः यह तम प्रत्ययस्य अर्थः अतिशयः अतिशय इच्छाग्राह्य अथवा अतिशयः संबंधः व्यापार विशिष्ट फलाश्रयत्व रूप संसर्ग
अत्यंतम अतिशय ग्राह्य प्रकर्षभूता ग्राह्य तरी अतिशय विशिष्टा इच्छा वा अतिशय विशिष्ट संसर्गो वा व्यापार विशिष्ट फलाश्रित रूप संसर्गो वा इति द्वैतं प्रतिभाति कुत्र अन्वयः तरी अतिशयस्य तमप प्रत्यार्थातिशयस्य क्व अन्वयः सनर्थेक्षायां प्रकृत्यर्थ संसर्गे वा इति द्वैतं प्रतिभाति इति द्वैते सति एकः नियमः अत्र आगतः अहं तं नियमम् इदानीं कथयामि सः नियमः कुत्र उल्लिखितः केनापि विदुषा अद्यावधि नोक्तः कुत्र अयं नियमः लिखितः वर्तते केवलं गुरुभिः अहम् अध्यापितः माम् अध्यापितवान् गुरुः तेनैव गुरुणा निर्दिष्टो अयं नियमः तत्परंपरया अहमपि तन्नियमं जानामि तम प्रत्ययस्य या प्रकृतिः गुरुचरणयुक्तं तम प्रत्ययस्य या प्रकृतिः तत्प्रकारीभूतो यो अर्थः तद्गता अतिशयत्वं तमपाद्योत्यते अयं नियमः पुनः अहं नियमं कथयामि तम प्रत्ययस्य या प्रकृतिः तत्प्रकारीभूतो यो अर्थः तद्गता अतिशयत्वं तमपाद्योत्यते यथा पटुतमः अहं लक्षणं नियमं संघटयामि पटुतमः इत्यत्र तम प्रत्ययस्य या प्रकृतिः तम प्रत्ययस्य प्रकृतिः का पटु इत्याकारिका प्रकृतिः तम प्रत्ययस्य या प्रकृतिः पटुरिति तत्र प्रकारीभूतो धर्मः पटुत्वरूपो धर्मः तद्गतम् एव अतिशयत्वं तमपाद्योत्यते तर्हि अतिशय पटुत्वगतम् एव अतिशयत्वं तमपा आगच्छति लक्षण समन्वयः अयं नियमः स्वाभाविकः सार्वत्रिकः कुत्र केनापि निर्दिष्टः ज्ञापितो वा लोकप्रसिद्धो वा न्यायसिद्धो वा कैश्चिदपि अद्यावधि विद्वद्भिः नैव विचिन्तितः केवलं यथा परम्परं संप्रदाये यथा परम्परम् अमुं नियमम् अहमपि अनुसरामि सर्वेपि एवं वदन्ति कथयिष्यन्ति चाग्रे इति यतोहि अयं नियमः सार्वत्रिकः लो गुरुनिर्दिष्टः परंपरा निर्दिष्टः अतः तम प्रत्ययस्य या प्रकृतिः तत्प्रकारीभूतो यो अर्थः तद्गतातिशयत्वं तमपाद्योत्यते यथा पटुतमः तम प्रत्ययस्य प्रकृतिः पटुरिति तत्र प्रकारीभूतो धर्मः पटुत्वं तद्गतं पटुत्वगतमेव अतिशयत्वं तमपद्योतयति एतावता लक्षणसमन्वयः किन्तु प्रकृतौ ईप्सित तमम इत्यत्र ईप्सित शब्दात् तम प्रत्ययः अतिशयने तम विष्णु सूत्रेण आगच्छति अतिशयने ईप्सितम ईप्सित तमम तर्हि तम प्रत्ययस्य प्रकृतिः का स्थितिः तम प्रत्ययस्य प्रकृतिः प्रकृतौ ईप्सित इति वर्तते ईप्सित शब्दः तम प्रत्ययस्य प्रकृतिः वर्तते तर्हि तम प्रत्ययस्य या प्रकृतिः ईप्सित पदमित्याकारिका प्रकृतिः तत्र प्रकारीभूतो यः धर्मः तो तम प्रत्ययस्य या प्रकृतिः ईप्सिति तत्र प्रकारीभूतो यो धर्मः संबंधः इच्छायां प्रकारीभूतः यद्यपि इच्छापि निरूपितत्वेन कर्म प्रत्यार्थैकदेशे प्रकारीभूतः इच्छापि वर्तते किन्तु इच्छागतम् अतिशयत्वं नैव वक्तुं शक्यते अन्यथा अनिच्छयापि ग्रामस्य गमने ग्रामं गच्छति इति प्रयोगानापत्तिः ध्येयम् तम प्रत्ययस्य प्रकृतिः ईप्सित इति तत्र प्रकारीभूतः धर्मः इच्छापि वर्तते संबंधोपि वर्तते संबंधः अपि प्रकारीभूतः आपधात्वर्थः संसर्गः व्यापार विशिष्ट फलाश्रित रूपः संसर्गः सोपि धर्मः प्रकारीभूतः एवं इच्छापि प्रकारीभूता वर्तते तम प्रत्ययस्य प्रकृत्यर्थे तम प्रत्ययस्य या प्रकृतिः तस्याः प्रकृतिः यो हि अर्थः तस्मिन् अर्थे ईप्सित पदस्य अर्थे इच्छापि प्रकारीभूता संबंधः अपि प्रकारीभूतः अतः प्रकारीभूतम् अर्थद्वयं वर्तते संबंधगता अतिशयत्वम् इदानीं प्रतिपादनीयं तमपा आहोष्यत धात्वर्थ व्यापार विशिष्ट फलाश्रयत्वगतम् अतिशयत्वं तमपा प्रतिपादनीयम् इति शंका इदानीं भवति तदा किं करणीयं ग्रंथकारः कथयति इच्छा यद्यपि प्रकारीभूता तथापि तद्गता अतिशयत्वं इच्छायां यत् अतिशयत्वं तन्न विवक्षितम् इच्छागतं तत्र अतिशयत्वं न तम प्रत्ययः द्योतयति कथं
यतो हि प्रयोगानुरोधात् लक्ष्यानुरोधात् लक्ष्यम स्थिति ग्रामं गच्छति, अनिच्छया गच्छति, इच्छा नास्ति, अनिच्छया गच्छति। तर्हि अनिच्छया ग्रामस्य गमने अतिशय विशिष्टा इच्छा नास्ति। ग्रामं गच्छति तत्र अतिशयिनी प्रशस्ता इच्छा, प्रकृष्टा इच्छा नैवास्ति। अतः अनिच्छया प्रकृष्टानिच्छया यदा ग्रामं गच्छति तदा ग्रामं गच्छति इति प्रयोगः न स्यात्। अतः ग्रामं गच्छति इति प्रयोग इति वाक्य प्रयोग प्रामाण्येन इच्छागतम अतिशयत्वं तम प्रत्ययः नैव उपस्थापयति, अपितु व्यापार विशिष्ट फलाश्रयत्वभूतम् एव अतिशयत्वं तम प्रत्ययः उपस्थापयति। तर्हि इदानीं तर्हि आपधात्वर्थः यः संसर्गः व्यापार विशिष्ट फलाश्रयत्वरूपः तद्गतमेव अतिशयत्वं तम प्रत्ययः इदानीं द्योतयति। यदि तद्गतम् अतिशयत्वं तम प्रत्ययः तर्हि संबंधगतं व्यापार विशिष्ट फलाश्रयत्वगतम् अतिशयत्वं द्योतयति। तर्हि व्यापार विशिष्ट फलाश्रयत्वे अतिशयत्वं कीदृशम् अतिशयत्वं कीदृशं प्राशस्त्यं संबंधगतं ग्राह्यं तदा अग्रे आगमिष्यति तमप प्रत्यय बलात्। यतो हि तमवर्थस्य अतिशयस्य संबंधे अन्वयः संबंधगतम् अतिशयत्वं स्वप्रयोज्यत्वरूपम् अतिशयत्वम् इदानीं ग्राह्यं। तस्मात् व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तत्र फले यदि व्यापारस्य यद् वैशिष्ट्यं तस्मिन् वैशिष्ट्ये स्वप्रयोज्यत्वरूपः यः संसर्गः आगच्छति तत्तु तमपबलात् आगच्छति। अतः स्वप्रयोज्यत्व संसर्गेण व्यापार विशिष्टं यत् फलं तदाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तद आश्रयः यः तस्य कर्म संज्ञा भवति। तर्हि यदि स्वप्रयोज्यत्व तमपबलादागतः अतएव यतः तमप बलात् तमप प्रत्यय बलात् संबंधे स्वप्रयोज्यत्व रूप अतिशयत्वम् आगतम् अतएव अग्नेः माणवकं वारयति इति वाक्ये माणवकस्य अपादान संज्ञा न भवति। यतो हि माणवकम् ईप्सित तमत्वेन विवक्षितम्, अग्निः ईप्सितत्वेन विवक्षितम्। अग्नेः माणवकं वारयति वारणार्थानाम् ईप्सितः। तर्हि अग्निः ईप्सित पदार्थः वर्तते, माणवकः ईप्सित तमत्वेन विवक्षितः, अग्निः ईप्सितत्वेन विवक्षितः। अतः विषय भेदेन अग्नेर्माणवकं वारयति इत्यादौ वारणार्थानाम् ईप्सितः इदं सूत्रं न तावत् माणवके प्रवर्तते। अन्यथा यदि स्वप्रयोज्यत्व रूपस्य संसर्गभूतस्य अतिशयस्य लाभः न स्यात् तदा ईप्सितत्वेन माणवकस्यापि ग्रहणं स्यात्, ईप्सितत्वेन अग्नेरपि ग्रहणं स्यात्। उभयोः ईप्सितत्वेन सत्वात् कर्तुः सूत्रस्यापि प्रवृत्तिः स्यात्। तदा वारणार्थानाम् ईप्सितः इदं सूत्रं कर्मसंज्ञा विधायक सूत्रं प्रति अपवादभूतं स्यात्। तदा कर्मसंज्ञां प्रबाध्य अवच्छेदावच्छेदेन अग्नौ माणवके उभयत्र पादानं स्यात्, जेन अग्नेः माणवकात् वारयति इति प्रयोगापत्तिः स्यात्। अतः संबंधगतम् अतिशयत्वं स्वप्रयोज्यत्व रूपम् अतिशयत्वं देयम्। तत्र कथम् अग्निः माणवके ईप्सितमत्वम् अग्नौ च ईप्सितत्वं जेन विषयभेदः स्यात्। सति विषयभेदे कर्मसंज्ञा विधायक अपादान संज्ञा विधायक सूत्रयोः परस्परं बाध्यबाधक भावो न भवति। यतो हि अग्नौ वारणार्थानाम् ईप्सिताः इति सूत्रं चरितार्थं, तस्मात् चरितार्थस्य सत्वात् निरवकाशत्वं नास्ति। अतः कर्मसंज्ञायाः बाधकं नास्ति विषयभेदात्। अतएव ईप्सितं पदार्थः ईप्सितोपि, अतः तत्र अपादान संज्ञायां प्राप्तायां सत्यां परत्वात् कर्मसंज्ञा माणवके अपादानं बाधते। अतएव तावत् माणवकस्य कर्मसंज्ञा अग्नेः तावत् अपादान संज्ञा इति तावत् अग्रे आगमिष्यति। किन्तु इदानीं यदि भवतां सर्वेषाम् इच्छा स्यात् तदा अहम् एतस्य विस्फोरणम् अहं करवाणि यत् अग्नेः माणवकं वारयति इत्यादौ कथं विषयभेदः अहं संक्षेपेण मया उक्तम्, इदानीं वैशद्येन उपस्थाप्यते, शृण्वन्तु भवन्तः।
तत्र ईप्सित तम इत्यस्य अर्थः मया निरूपितम्। ईप्सित तन्नाम कर्तृ ईप्सित प्रकृत धातु पात्र प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं वैशिष्ट्यञ्च स्वप्रयोज्यत्वेन स्ववाचक धातुवाच्यत्वेन एतद् रीत्या यत् कश्चित् पदार्थः सः ईप्सित तम पदार्थः। क्रमशः अहम् आगच्छामि, तत्र न गच्छामि, अग्रे आगमिष्यति वारणार्थानां सूत्रे। तर्हि इदानीं निश्चितम् इदं जातं यत् तमप प्रत्ययबलात् अपधात्वर्थ संबंधे अतिशयत्वेन स्वप्रयोज्यत्व रूपस्य अतिशयत्वस्य ग्रहणं जातम्। एतावता व्यापार विशिष्ट फलाश्रयत्व इत्याकार के अर्थे धात्वर्थे वैशिष्ट नियामकत्वेन एकः संबंधः तमप बलादागतः स्वप्रयोज्यत्व रूपः। किंच द्वितीयः संसर्गः अपि भवद्भिरनुभूयते, सर्वैरनुभूयते। स्ववाचक धातुवाच्यत्वं प्रकृत धातु वाच्यं फलं ग्राह्यं, यद् धातुवृत्ति व्यापारः ग्राह्यः तद् धातुवृत्ति फलमपि ग्राह्यं वाच्यं। तो प्रकृत धातु तत्र स्ववाचक धातुवाच्यत्व स्ववाचक धातुवाच्यत्वेन स्वप्रयोज्यत्वेन उभय संसर्गेण व्यापार विशिष्टं फलं विवक्षितं वर्तते। स्ववाचक धातुवाच्यत्वं कथम् आगच्छति? स्वप्रयोज्यत्वम् अयं संसर्गः आगतः तमप बलात्। यदि तमप प्रत्ययः न स्यात्, स्वप्रयोज्यत्वस्य लाभः न स्यात्, तदा अग्नेर्माणवकं वारयति इत्यत्र विषयभेदाभावात् समान विषयत्वेन कर्मसंज्ञापादान संज्ञयोर्बाध्यबाधक भावः स्यात्। अतः अपवादत्वेन उभयत्र अग्नौ माणवके च अपादान संज्ञैव स्यात्। अग्नेः माणवकात् वारयति प्रयोगापत्तिः स्यात्। अतः तमपग्रहणम् आवश्यकम् इति मया प्रपञ्चितम्। किंच द्वितीयः सम्बन्धः स्ववाचक धातुवाच्यत्वम् इति कथम् आगच्छति? स्ववाचक धातुवाच्यत्व संसर्गः कथम् आगच्छति? स्ववाचक धातुवाच्यत्व संसर्गः आगच्छति कर्तुरीप्सितमम् इति सूत्रे कर्तृबलात्, कर्तृपद बलात्, कर्तृग्रहण सामर्थ्यात्। कर्तुरीप्सितमं कर्म इत्यस्मिन् सूत्रे कर्तृग्रहणं कृतं वर्तते। भवद्भिः पठितं कर्तुरीप्सितमम् इत्यस्मिन् सूत्रे कर्तृग्रहणं किमर्थं न देयं? तर्हि कर्तृग्रहणं न दीयते, तदा कर्तुः लाभः कथं भविष्यति? मध्ये कर्तुः लाभः कथं भविष्यति? व्यवधानमागच्छति कस्यचित्। तर्हि कर्तुरीप्सितमम् इत्यस्मिन् सूत्रे कर्तृपदं यदा न दीयते तदा का क्षतिः? तदा इच्छायाः कर्तृनिष्ठत्वेन कारकाधिकाराद् वा लाभः सिद्धः। कः लाभः? प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय भूतस्य। अहं मध्ये वारं दयारामदासः कश्चित् अध्यापकः जयपुरात् फोनं करोति, व्यवधानम् उत्पादयति। अहम् उक्त्वा हलो पुनः अहं कथयामि। तर्हि मध्ये व्यवधानं कश्चित् अध्यापकः उत्पादयति। सः इच्छति पठनं, वारं एवं कथयति, माम् अपि पृथक् अध्यापयतु भवान्, किम् अहं करवाणि। तर्हि कर्तुरीप्सितमम् इत्यस्मिन् सूत्रे कर्तृपदं न दीयते, किंतु यदि व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा तदा इच्छा किं निष्ठा ग्राह्या? कर्तृनिष्ठैव। तर्हि कर्तृनिष्ठा एव इच्छा ग्राह्या। एतावता इच्छा बलादेव कर्तुः बोधाल कर्तृलाभः भविष्यति। किंच कारकाधिकारात् कर्तृलाभः। कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्वं ग्राह्यम्। कारकस्य अधिकारः। तर्हि व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा, तर्हि किं वृत्ति व्यापारः? तदा कर्तृनिष्ठा इच्छा। अतः इच्छया कर्तुः लाभः तद्वृत्ति व्यापारः। आहोषित कारकाधिकारात् प्रकृत धातु पात्र प्रधानीभूत व्यापार विशिष्ट फलाश्रय वृत्ति व्यापार प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय वृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा ग्राह्य। तर्हि कारकाधिकाराद् वा आहोषित
इच्छा कर्तृनिष्ठैवितिरीत्या वा कर्तुः लाभ संभवात् पुनः सूत्रे कर्तृग्रहण न देयम्। भवद्भिः अधीतं मासेषु अश्वं बध्नाति। सिद्धांत कौमुद्याम सर्वैरेव अधीतं कर्तुः किं मासेषु अश्वं बध्नाति। मासेषु अश्वं बध्नाति इत्यादौ मासेषु प्रसक्तम अश्वम अन्यत्र देवदत्तः बध्नाति इति धिया इदं प्रत्युदाहरणं ग्रंथे दत्तं वर्तते। मासेषु अश्वं बध्नाति तर्हि इदानीं यदि कर्तुः पदं न दीयते तदा कथम आगच्छति मासेषु इत्यस्य कर्म संज्ञापत्तिः कर्मत्वापत्तिः। यतोहि कारकवृत्तिव्यापारः अंगीक्रियते। कारकवृत्तिव्यापार विशिष्ट फलाश्रयत्व प्रकार एवं अर्थः क्रियते। तर्हि प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रयः यथा देवदत्तः प्रकृत पदं न दीयते कारकाधिकारादेव कारकवृत्तिः यः कश्चित् व्यापाराश्रयः यथा कारकं देवदत्तः तथैव कारकम् अश्वः अपि वर्तते। मासेषु अश्वं बध्नाति देवदत्तः। अत्र यथा देवदत्तः कर्तृकारकं बन्धनक्रियायाः तथैव कर्तृकारकं भक्षणक्रियायाः कर्तृकारकम् अश्वोऽपि कर्तृकारकं वर्तते। अश्वः अपि कर्ता भक्षणक्रियायाः। तर्हि भक्षणक्रिया निरूपित कारकत्वम् अश्वे। तर्हि कारक वृत्ति यह व्यापारः तदाश्रय वृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा यदि एवं भूतः अर्थः क्रियते तदा अश्ववृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा कीदृशी। अश्ववृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा वर्तते अयं मासः मदवृत्ति व्यापारजन्य फलाश्रयो भवतु। यतोहि अश्वः अपि कारकं वर्तते। कारक वृत्ति ही इच्छा अंगीक्रियते। यदि कारक वृत्ति ही इच्छा अंगीक्रियते क्यों यतोहि इच्छा यदि किंचित वृत्तिरेव भवति। अतः कारक वृत्ति यदा इच्छा क्रियते तदा यथा कारकं देवदत्तः तदवृत्ति इच्छा अंगीक्रियते व्यापार विशिष्ट फलाश्रयत्व प्रकारिका तथैव कारकम् अश्वोऽपि कारकं वर्तते तदवृत्ति इच्छा किम अयं मासः मदवृत्ति व्यापारजन्य फलाश्रयवान् भवतु इत्याकारिका इच्छा व्यापार विशिष्ट फलाश्रयत्व प्रकारिका अश्वस्यापि इच्छा अश्वः कारकम्। तर्हि मासस्यापि कर्मत्वापत्तिः अतः कर्तृपदं देयम्। भवद्भिरधीतं सिद्धांत कौमुद्यां कर्तृपदं न दीयते कारकाधिकारादेव कारकवृत्ति इच्छांगी क्रियते कारकाधिकारादेव किं वृत्ति इच्छा इति जिज्ञासायां कर्तृवृत्ति कारकवृत्ति वा। यदि कारकवृत्ति इच्छा अंगीक्रियते तदा यथा देवदत्तवृत्ति इच्छा तथैव अश्ववृत्तिरपि इच्छा अश्वः अपि कस्याञ्चित् क्रियायाः कर्ता एव। अतः कर्तृवृत्ति इच्छा यदि अश्वस्य अत्र गृह्यते कर्तृपदं नास्ति यस्य कस्यापि कारकस्य इच्छा अंगीक्रियते तर्हि अश्वः अपि कारकं तदवृत्ति इच्छा वर्तते अयम् मासः मदवृत्ति व्यापारजन्य फलवान् फलाश्रयो भवतु। अतः व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयता विशिष्टः कारकं वर्तते मासः मासस्यापि कर्मत्वापत्तिः मासान् अश्वं बध्नाति इति प्रयोगः स्यात्। अतः कर्तृपदं दीयते। किन्तु विचारयन्तु कर्तृपद दाने किं मासस्य कर्म संज्ञा न भविष्यति भविष्यत्येव। यथा देवदत्तः कर्ता बंधन क्रियाया तथैव अश्वः अपि कर्ता भक्षण क्रियाया। तर्हि कर्तृवृत्ति इच्छा यदि अंगीक्रियते कर्तुः आस व्यापार विशिष्ट फलाश्रयत्वेन इच्छा क्रियते तर्हि कर्तृवृत्ति इच्छा यदि अंगीक्रियते तदा भक्षण क्रियायाः कर्ता अश्वः। अश्ववृत्ति इच्छा तदेव वर्तते अयं मासः व्यापारजन्य फलाश्रयो भवतु। तर्हि पुनरपि मासस्य कर्मत्वापत्तिः अतः कर्तृपद दानेपि मासस्य पुनरपि कर्मत्वापत्तिः कर्तृपदं व्यर्थम्। तदेव कर्तृपदं व्यर्थीभूय ज्ञापयति व्यर्थीभूय बोधयति। किम अत्र संबंधे न केवलं स्वप्रयोज्यत्व रूपः व्यापार विशिष्ट फलाश्रयत्वे व्यापारस्य फले वैशिष्ट्य नियामके संबंधे न केवलं तमपबलात् स्वप्रयोज्यत्वं ग्राह्यम् अपितु स्ववाचक धातुवाच्यत्वमपि ग्राह्यम्। कर्तृबलात् यदि स्ववाचक धातुवाच्यत्वं नांगीक्रियते तदा कर्तृपद दानेपि मासस्य कर्मत्वापत्तिः। अतः स्ववाचक धातुवाच्यत्वं निवेश्यम्। यदि स्ववाचक धातुवाच्यत्वं निवेश्यते तदा सूत्रार्थः कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा वैशिष्ट्यंच स्ववाचक धातुवाच्यत्व। यदि कर्तृपदेन मासेषु अश्वं बध्नाति यदि कर्तृपदेन चैत्रः अंगीकृतः तद्वृत्ति इच्छा व्यापार विशिष्ट फलाश्रयत्व प्रकारिका वैशिष्ट्यंच स्ववाचक धातुवाच्यत्वं
स्ववाचक धातुवाच्यत्वं तर्हि बंध धातुरर्था रज्जु शंकु संयोगानुकूल व्यापारः। स्वपदेन स्ववाचक धातुवाच्यत्व स्वपदेन किंग्राह्य व्यापारः। कस्य धातुर व्यापारः? कस्य व्यापारः? देवदत्तस्य व्यापारः। कहा? रज्जु शंकु संयोगानुकूल व्यापारः। स्वव्यापारवाचक धातु बंध धातु तद वाच्यम फलम भक्षणं नासति जेन मासस्य कर्म संज्ञा स्यात्। बंधनाश्रयः बंधन रूप फलस्य व्यापारवाचक धातु वाच्यम फलम यद बंधनम यतो ही बंधन व्यापारवाचकः व्यापारवाचकः धातुः स्ववाचक व्यापारवाचकः धातुः बंध धातुः वर्तते। स्ववाचक व्यापारवाचक धातुवाच्यम फलम बंधनम न तु भक्षणम। अतः भक्षणाश्रयस्य मासस्य कर्म संज्ञा न भवति। प्रथम संबंध दानेन स्ववाचक धातुवाच्यत्व रूपस्य प्रथमस्य संसर्गस्य प्रदानेन मासे स्वस्वं बध्नाति इत्यत्र मासाणां कर्मत्वं न भवति। यतो हि भक्षणं यद्यपि देवदत्त व्यापार प्रयोज्यं वर्तते, देवदत्त वृत्ति ही यहाँ बंधन व्यापार तद व्यापारेण प्रयोज्यम किंतु व्यापार वाचक धातु वाच्यं नास्ति। भक्षणं तावद भक्ष धातुवाच्यं फलम न तो बंध धातुवाच्यं फलम। व्यापार से प्रयोज्यम वर्तते अयम अश्वः पुष्टो भवेत्, अयम मदीयः अश्वः मांस भक्षण द्वारा पुष्टो भवेत्। पुष्ट्यर्थम यदा बध्नाति देवदत्तः क्षेत्रे मासक क्षेत्रे देवदत्तः अश्वं पुष्ट्यर्थम बध्नाति तदा भक्षणं बंधन प्रयोज्यम। तो बंधन प्रयोज्यस्य भक्षणस्य सत्वेपि इदं भक्षणं बंध व्यापारवाचकः यः बंध धातुः तद वाच्यं फलं भक्षणं नास्ति। अतएव भक्षणाश्रयस्य मासस्य कर्म संज्ञा न भवति। अपितु व्यापारवाचक धातुवाच्यं फलं रज्जु शंकु संयोगः। अतः रज्जु शंकु संयोग आश्रयस्य अश्वस्यैव कर्म संज्ञा न तु मासस्य। अतएव कर्तृग्रहण बलात् अत्र स्ववाचक धातुवाच्यत्वम् इति फलम् इति संबन्धः निवेशति। एतावता ईप्सितमम् इत्यस्य अर्थः आगतः। व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तद विशिष्टः यः आश्रयः तक्षाली जत्कारकम् आश्रयभूतं जत्कारकं तत्कर्म संज्ञकं स्यात्। वैशिष्ट्यं च स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्व उभय संसर्गेण स्वप्रयोज्यत्वं कथं लभ्यते तमपबलात् स्ववाचक धातुवाच्यत्वं कथं लभ्यते सूत्रस्थ कर्तृग्रहण बलात्। तमप बलात् कथम लभ्यते यतो हि तम प्रत्ययातिशयस्य संबंधगतं अतिशयस्य ग्रहणं भवति। यतो हि तम प्रत्ययस्य या प्रकृतिः तत्प्रकारीभूतो यो अर्थः तद्गतातिशयत्वं तमपाद्योच्यते। अतएव इच्छायां नान्वयः अन्यथा कदाचित् स्वल्पेक्षया यदि ग्रामं गच्छति तदा ग्रामं गच्छति इति प्रयोगः न स्यात्। अतएव तत्र इच्छायाम् एतस्य अन्वयो न भवति, सम्बन्धे अतिशयस्य अन्वयः भवति। अतः तद्गतम् अतिशयत्वं स्वप्रयोज्यत्व रूपं येन अग्नेः माळवकं वारेति इत्यादौ न दोषः। यद्यपि अग्नेः माळवकं वारेति इत्यस्मिन् विषये वैसद्येन विवेचनं नास्माभिः इदानीं कृतं यतो हि ग्रन्थे आगमिष्यति। अतः परित्यक्तः। इदानीं पुनः भवन्तः विचारयन्तु यदि ईप्सित तमस्य अयम अर्थः यः अस्माभिः कृतः सः एकः। यतो हि ईप्सितं तावद् अर्थद्वये प्रसिद्धम्। एकः अर्थः ईप्सितस्य अभीप्सितम् अभिप्रेतम्, एकस्तावत् व्यापार विशिष्ट फलाश्रयत्व प्रकारक इच्छोद्देश्यभूतम्। तरी व्यापार विशिष्ट फलाश्रयत्व प्रकारक इच्छोद्देश्यभूतम् इच्छोद्देश्यभूतः यः ईप्सितस्य अर्थः सः अर्थः यौगिकः। यौगिक ईप्सित शब्द बलात् अयम अर्थः आगच्छति। यतो हि ईप्सित शब्दो द्विविधः यौगिकः रूढश्च। अभिप्रेतपरः ईप्सित शब्दः रूढः। व्यापार विशिष्ट फलाश्रयत्वेन इच्छा उद्देश्य रूपे अर्थे ईप्सित शब्दः यौगिकः। अत्र सूत्रे यौगिकः एव गृहीतव्यः नाभिप्रेतपरः। कथम्? अतएव कर्तुः इति सूत्रे अक्तश्च वर्तमाने इति षष्ठी। यदि ईप्सित शब्दः अभिप्रेतपरः स्यात्, रूढः अभिप्रेतपरः रूढः स्यात्, यौगिकः न स्यात्, व्यापार विशिष्ट फलाश्रयत्व प्रकारक इच्छोद्देश्य भूतः न स्यात्, तदा कर्तुः इत्यत्र षष्ठी कर्तरि नागच्छेत्। अक्तश्च वर्तमाने सूत्रस्य प्रवृत्तिः न स्यात्, यतो हि न तु अक्ता प्रत्ययः स्यात् न वा अक्तश्च वर्तमाने सूत्रस्य प्रवृत्तिः स्यात्।
तदा दोषः कः स्यात्। यदि कर्तरि षष्ठी नागच्छेत् ईप्सित शब्दः येन अभिप्रेतपरः स्यात्, अभिप्रेतार्थकः यदा ईप्सित शब्दः तदा कर्तुः इत्यत्र षष्ठी शेषे आगमिष्यति। अतस्य शेषस्य संसर्गस्य तत्र संसर्गस्य अन्वयः कुत्र भविष्यति, अभिप्रेत पदार्थे इच्छाया। यह अभिप्रेतः तस्मिन् अर्थे अन्वयः। तर्हि कर्तुः इत्यत्र यदि शेषे षष्ठी तर्हि शेषः संसर्गः स च वृत्तित्वरूपः। तर्हि कर्तृवृत्ति अभिप्रेतस्य, कर्तृवृत्ति इच्छोद्देश्यस्य कर्तृवृत्ति अभिप्रेतस्य कर्म संज्ञा भविष्यति। यतोहि ईप्सित शब्दस्य अर्थः अभिप्रेतः। अभिप्रेत परः यदि ईप्सित शब्दः स्यात् तर्हि अतिशयेन अभिप्रेतः यः कश्चित् अभिप्रेतो नाम इच्छा, कर्तृवृत्ति इच्छा विशिष्ट शिक्षाश्रयस्य अभिप्रेतस्य इत्यस्य अर्थः इच्छाश्रयस्य, तो कभी कर्तृवृत्ति या इच्छा तदाश्रयस्यैव कर्म संज्ञा स्यात्। एवं भूतार्थः स्यात् तत्र व्यापार विशिष्ट फलाश्रयत्वम् एवं नागच्छेत्। यदि रूढ़ा स्यात् तदा कर्तरि षष्ठी न स्यात्, संसर्गे शेषे षष्ठी स्यात्। यदि शेषे षष्ठी स्यात् तदा दोषः कुत्र अस्ति विचारयन्तु। यदि रूढ़ायं शब्दः अतएव नागेशभट्टः कथयति अत्र सूत्रे ईप्सित शब्दः नाभिप्रेत परारूढ़ः अपितु आपनोते सनन्तात् कर्मणि अक्ता प्रत्ययः कर्तुः कर्तरि षष्ठी एतत् सर्वं निरूपयति मूले नागेशभट्टः। कथं, यतोहि यदि अभिप्रेत परायं शब्दः स्यात् तदा षष्ठी कर्तरि नागच्छेत्। यदि कर्तरि षष्ठी नागच्छेत् तदा शेषे षष्ठी आगच्छेत्। अशेष षष्ठ्यां सत्यां कर्तृवृत्ति अभिप्रेतस्य इच्छा विषयीभूतस्य पदार्थस्य यदा कर्म संज्ञा स्यात् तदा घटे नैल्यं करोति। एतस्मिन् वाक्ये घटे इति सप्तम्यन्तस्यापि कर्म संज्ञा स्यात्, परत्वात् कर्म संज्ञैव स्यात्। यथा नैल्यम् इत्यत्र कर्म संज्ञा घटे इत्यस्य। यतोहि अत्र कर्तुः इच्छा कीदृशी वर्ते, कर्तुः अभिप्रायः अभिप्रेतः कः, अयं घटः नीलत्वान् भवतु, नैल्य विशिष्टः भवतु। तो अयं घटः नैल्य विशिष्टः इत्याकारकः यः अभिप्रेत परः इच्छा विषयीभूतः, अभिप्रेतो नाम इच्छा विषयः, तर्हि इच्छा विषयः घटः। इच्छा वर्तते, घटः नैल्य गुण विशिष्टः। यदि नैल्य गुण विशिष्टः अयं घटः तर्हि इच्छा विशेषस्य घटस्य कर्मत्वापकर्तृवृत्ति इच्छा विशेष्यस्य विषयस्य घटस्य परत्वात् कर्मत्वापत्तिः। अतएव नागेशः कथयति नाभिप्रेतपरः रूढ़ः अपितु यौगिकः। यदि यौगिकः तदा आप धातोः सनन्तात् अक्ता प्रत्ययः। यदि यौगिकश्चेत् तदा षष्ठी कथम् आगमिष्यति, तदा कथयति कर्तरि अक्तश्च वर्तमाने सूत्रेण कर्तरि षष्ठी वर्तमानकालिक शक्तिमतः अक्ता प्रत्ययस्य योगे। वर्तमानकालिकस्य शक्तिमतः अक्ता प्रत्ययस्य योगे अक्तश्च वर्तमाने इति सूत्रेण कर्तरि षष्ठी। यतोहि ईप्सित शब्दे सनन्तात् धातोः ईप्स धातोः यः अक्ता प्रत्ययः मतिबुद्धि पूजार्थेभ्यः इति सूत्रात् आगतः सः अक्ता प्रत्ययः वर्तमान काले कर्मणि वर्तमाने अर्थे तस्य अक्ता प्रत्ययस्य शक्तिः। अतः वर्तमान कालिक शक्तिमतः अक्ता प्रत्ययस्य योगे कर्तरि षष्ठी। यदि कर्तरि षष्ठी आगता तदा कर्तुः इत्यत्र यः गस् प्रत्ययः आगतः तस्य गस् प्रत्ययस्य अर्थः अपि कर्ता, प्रकृत्यर्थः अपि कर्ता। प्रकृतिभूतः यः कर्तृशब्दः तस्यापि अर्थः कर्ता, प्रत्यार्थः यः गस् प्रत्यार्थः यः सोऽपि अर्थः कर्ता। तर्हि कर्ता कर्ता प्रकृति प्रत्यार्थयोः परस्परम् अन्वयः कथं स्यात्, घटो घटः इतिवत् अन्वयो न भविष्यति। यतोहि तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्म भेदः कारणम्। धर्मितावच्छेदकता संसर्गेण शाब्दबोधं प्रति तद्धर्म भेदः कारणम्। तर्हि घटो घटः इत्यत्र शाब्दबोधो कथं न भवति, यतोहि धर्मितावच्छेदकता संसर्गेण घटत्वे घटत्वप्रकारताक् शाब्दबोधो न भवति। तद्धर्मभेदस्य अभावात् तद्धर्मभेदः नास्ति। अतः तद्धर्मभेदस्य नियामकस्य व्युत्पत्तिः सत्वात् यथा घटो घटः इत्यत्र न शाब्दबोधः अत्रापि कर्ता कर्ता इत्यत्र धर्मितावच्छेदकता संबंधेन कर्तृत्वे यदि शाब्दबोधः इष्टः तदा अत्र तद्धर्मभेदः उद्देश्यतावच्छेदक विधेययोः तत्र भेदः अपेक्षितः। तर्हि उद्देश्यतावच्छेदक विधेययोर्भेदः नास्ति, तद्धर्मभेदः नास्ति। अतः तद्धर्मभेदस्य अभावात् अत्र शाब्दबोधो न भविष्यति यथा घटो घटः।
घटम उद्देश्य तत्र घटत्वस्य विधान उद्देश्यतावच्छेदकं घटत्वं विधेयश्च घटत्वम् अतः उद्देश्यतावच्छेदक विधेयोः तत्र ऐक्यात् यथा तत्र शाब्दबोधो न भवति अत्रापि कर्तारम् उद्देश्य कर्तृत्वं विधीयते अतः उद्देश्यतावच्छेदक कर्तृत्वस्य विधेयस्यापि कर्तृत्वस्य ऐक्यात् अत्रापि शाब्दबोधो न भविष्यति इति आगच्छति कर्तरि षष्ठी पक्षे। अत्र इदानीं शाब्दबोधाय किं क्रियते तदा वक्तव्यम्। अत्र सूत्रे कर्तुरीप्सितमम् इत्यस्मिन् सूत्रे कर्तृपदं न कर्तृसंज्ञकपरः क्री धातु घटितं यत् कर्तृपदं तत् कर्तृसंज्ञकपरः नास्ति अपितु प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय स्वतंत्रपरः न तो कर्तृसंज्ञकपरः। तर्हि प्रकृतिः गस प्रत्ययस्य या प्रकृतिः कर्तृति प्रकृतिः तत् प्रकृत्या कर्तृसंज्ञकः न ग्राह्यः अपितु प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय रूप स्वतंत्रः ग्राह्यः। यदि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयः प्रकृत्यर्थः प्रत्यार्थः व्यापाराश्रयः व्यापारस्य धातुलभ्यत्वात् अनन्यलभ्यो हि शब्दार्थः आश्रय मात्रं गसर्तः तर्हि गस प्रत्यार्थः आश्रयः प्रकृत्यर्थः प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयः तर्हि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयम् उद्दिश्य आश्रयम् उद्दिश्य प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयत्वं विधीयते। यह गस प्रत्यार्थः आश्रयः व्यापारस्य धातुलभ्यत्वात् आश्रय मात्रम् उद्दिश्य किं बोधयितुम् इच्छामि आश्रयम् उद्दिश्य प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयत्वं बोधयितुम् इच्छामि। अतः उद्देश्यतावच्छेदकम् आश्रयत्वं विधेयश्च प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयत्व रूपभूतम् अतः विधेये अधिकावगाही न ज्ञानस्य सत्वात् यथा घटो नीलघटः नव्यनैयायिकानां मते शाब्दबोधः तथा तद्रीत्या अत्रापि शाब्दबोधो भविष्यति न क्षतिति केषाञ्चिन् मतम्। विधेय अधिकावगाही ज्ञानस्य सत्वात् यथा घटमुद्दिश्य नीलघटत्वं विधीयते तर्हि नीलस्य अधिकस्य सत्वात् यथा तत्र शाब्दबोधः तथैव अत्रापि आश्रयमुद्दिश्य प्रधानीभूत व्यापाराश्रयत्वं विधीयते तर्हि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयत्व रूपस्य विधेयस्य अधिकस्य ज्ञानस्य अवगाहीभूतस्य ज्ञानस्य सत्वात् अत्रापि शाब्दबोधो अभेदेन भविष्यति। तस्मात् प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रया भिन्न यह आश्रयः तर्हि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रया भिन्न आश्रयः अर्थः कस्य कर्तृपदार्थस्य कर्तुः इत्याकारकस्य। तर्हि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रया भिन्नः यः आश्रयः तस्य आश्रयस्य वृत्तित्वेन इच्छायाम् अन्वयः। तर्हि प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रया भिन्नः यः आश्रयः तद्वृत्ति या इच्छा स च व्यापार विशिष्ट फलाश्रयत्व प्रकारिका फले वैशिष्ट्यं स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्वे तदुभय संबंधे एतद्रीत्या इदानीं सूत्रार्थः अस्माभिः सम्पादितः। किन्तु अत्र कर्तृपदं प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय रूप स्वतंत्र परः न तो कर्तृसंज्ञक परः तत्र किं प्रमाणम् तदा इदानीं वक्तव्यम्। अपादानं चाहीयरुहोः इत्यस्मिन् सूत्रे अहीयरुहोः इत्याकारक निषेधभूतं यत्पदं तत्पदं व्यर्थीभूय ज्ञापयति यदत्र सूत्रे कर्तृपदं न कर्तृसंज्ञक परम् अपितु प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रय रूप स्वतंत्र परः इति आहीय इत्याकारकं निषेधभूतं पदम् इदानीं व्यर्थीभूय बोधयति। एतस्मिन् विषये श्वः अहं कथयिष्यामि यतो हि इदानीम् अत्रैव समयः अवसरः समाप्तः। अत्र अतीव श्रान्तोऽपि अहमस्मि अतः एतस्मिन् विषये महान् विचारः अत्र सूत्रे वर्तते। अल्पीयसाकालेन संक्षेपेण च अस्माभिः सर्वं विवेचितं। भवन्तः अभ्यासं विधाय पुनः आगच्छन्तु। अहं सर्वान् नमस्करोमि अत्रैव समापयामि। धन्यवादाः। नमस्कारः।